शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयं भगवद्गीतायाः षोडशाध्यायं पठामः। षोडशाध्यायस्य परिचयः गतकक्षायां परिचयः दत्तः। षोडशाध्यायस्य नाम दैवासुरसम्पद्विभागयोगः इति। दैवी सम्पत् तथा आसुरी सम्पत् इति सम्पत् द्वयं वर्तते। दैवी सम्पत् मोक्षाय भवति, आसुरी सम्पत् बन्धाय भवति इत्यपि अत्र उक्तमस्ति। साधकानां विषये साधकैः किं प्राप्तव्यम् इत्युक्ते दैवी सम्पत् प्राप्तव्या। साधकैः दैवी सम्पत् एव प्राप्तव्या, आसुरी सम्पत् त्यक्तव्या अथवा परिहातव्या इति अत्र विषयः। अत्र अस्मिन् अध्याये प्रथमश्लोकः अस्माभिः पठितः। वयं सत्त्वसंशुद्धिः आरम्भे एव श्रीकृष्णः किं करोति? प्रथम द्वितीय तृतीय त्रिषु श्लोकेषु सूक्ष्मरूपेण सूक्ष्मरूपेण इति न विस्तरेण एव दैवी सम्पत् कीदृशी भवति, के गुणाः सन्ति। सम्पत् इत्युक्ते धनरूपेण न भवति खलु। गुणाः एव सम्पत्। गुणाः एव सम्पत्। धनरूपेण सम्पत् अन्या भवति। धनरूपेण यत्र कुत्रचित् अस्माभिः प्रयाणं करणीयं चेत् धनमपेक्षितं भवति, तत्र सम्पत् अन्या भवति। परन्तु अत्र साधनमार्गे अस्माकं वित्तं कीदृशं वित्तम् इत्युक्ते श्रद्धा वित्तो भूत्वा इति उपनिषद् वदति। श्रद्धा एव वित्तम्। एवमेव न केवलं श्रद्धा, अन्य श्रद्धा इत्युक्ते अन्ये गुणाः अपि आगच्छन्ति। अन्ये गुणाः के? ते गुणाः त्रय अत्र त्रिषु श्लोकेषु आहत्य आहत्य कति गुणाः उक्ताः इत्युक्ते षड्विंशतिगुणाः उक्ताः। षड्विंशति इत्युक्ते 26 गुणाः अत्र कैरेक्टरिस्टिक्स् इति वदामः खलु। एते अभ्यसनीयाः साधकैः। एते गुणाः प्रयत्नेन अभ्यसनीयाः इति अत्र विषयः। अभयं, तत्त्वसंशुद्धिः, ज्ञानयोगव्यवस्थितिः, दानं, दमः, यज्ञः, स्वाध्यायः, तपः, आर्जवम् इत्यादीनि सर्वाणि प्रथमश्लोके उक्तानि गुणाः उक्ताः। इदानीं द्वितीय तृतीय श्लोकयोः अपि एते एव एतादृशान् गुणान् एव वयं पश्यामः। द्वितीयश्लोकम् इदानीं पश्यामः। श्रीनिवासः कृपया पठतु। अहिंसा। तथैव अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपैशुनम् दया भूतेष्वलो लुप्त्वं मार्दवं ह्रीरचापलम्। उत्तमम्। हिंसा, सत्यम्, अक्रोधः, त्यागः, शान्तिः, अपैशुनम्, दया भूतेषु अर्थात् भूतेषु दया इति। दया भूतेषु, अलोलुप्त्वं। दया भूतेषु इति एक एव गुणः। अलोलुप्त्वं, मार्दवं, हरीः, अचापलम् इति प्रायः 10 गुणाः वा 8 9 गुणाः अत्र उक्ताः। अहिंसा तत्र इदानीम् अर्थं एतेषां गुणानाम् अर्थः कः इति वयं पश्यामः इदानीम्। अहिंसा। अहिंसा इत्युक्ते अहिंसा इति शब्दः सर्वत्र श्रूयते। अहिंसा इति शब्देन नान् वयलेन्स् इति सर्वत्र श्रूयते एव। किम् एतत् नान् वयलेन्स् इत्युक्ते अहिंसा? शङ्कराचार्याः लिखन्ति प्राणिपीडावर्जनम् इति ते लिखन्ति। शङ्कराचार्याणां भाष्यमिदं यदि वयं पश्यामः चेत् अहिंसा प्राणिपीडावर्जनम् अर्थात् प्राणिनां पीडावर्जनम्। प्राणिनां पीडा किं भवति? हिंसा भवति। प्राणिनां पीडावर्जनम् अहिंसा भवति इति। पीडा कीदृशी भवति? शरीरस्य पीडा अपि भवति, मनसः अपि पीडा भवति। यदि वयं कस्यापि विषये अथवा किमपि निन्दां कुर्मः, निन्दामः, कमपि निन्दामः अथवा ताडयामः चेत् शरीरपीडा भवति। निन्दामः, तूष्णीं निन्दामः अथवा किमपि अभियोगं तस्य उपरि वयं कुत्राचित् वदामः, ओ अयं दुष्टः इति अन्यैः सह वयं वदामः, अन्यानां पुरतः वदामः।
एवं तदानीं किं भवति, तस्य मनसि अपि पीडा भवति। अतः अहिंसा इत्युक्ते प्राणिपीडा, पीडा द्विविधा भवति। शारीरपीडा भवति, मानसः पीडा अपि भवति। द्वयोः अपि वर्जनम् अपेक्षितमस्ति, द्वयोः अपि। एवं पीडां कस्मात् कारणात् कुर्वन्ति जनाः इत्युक्ते अस्माकं सुखं, पीडावशात् अस्माकं सुखं प्राप्यते इति, लभ्यते इति। अस्माकं सुखं केचन जनाः एवमपि भवन्ति, तूष्णीम् अन्यानां पीडां कृत्वा आनन्दम् अनुभवन्ति, सैडिस्ट् इति आङ्ग्लभाषायां वदामः। परन्तु हिंसा बहवः जनाः कस्मात् कारणात् कुर्वन्ति, स्वलाभाय कुर्वन्ति, स्वलाभाय अन्येषां पीडां कुर्वन्ति। सैडिस्ट् अत्यन्तं विरलाः सन्ति, परन्तु जनाः हिंसां कस्मात् कारणात् कुर्वन्ति इत्युक्ते हिंसां स्वलाभार्थमेव कुर्वन्ति। अहिंसा इत्युक्ते यः यः कश्चित् साधनमार्गे प्रविष्टः, सः किं करोति, साधनमार्गे यः प्रविष्टः किमपि प्राप्तव्यमिति तस्य न भवति। तं पीडयित्वा एतत् मया प्राप्तव्यम् इति तस्य मनसि न भवति। एनं पीडयित्वा एतत् तत् समीपात् स्वीकरिष्यामि इति भावना न भवति। अत एव तस्य सः अहिंसा, तादृशी भावना अहिंसा इति वदामः। अहिंसा अस्माभिः अस्माकं स्वभावे भवतु इति अत्र विषयः। अहिंसा अस्माकं स्वभावः भवतु इति। अनन्तरं च सत्यं, सत्यमेव सत्यं, सत्यमिति इत्यपि अयं शब्दः अपि अत्यन्तं परिचितः शब्दः। सत्यं सत्यमिति शब्दस्य अर्थः कः? शङ्कराचार्याः अप्रिय अनृतवर्जनम् इति लिखन्ति। अप्रिय अनृतवर्जनम्, अप्रियमपि न वक्तव्यमिति। अप्रियं यद्यपि सत्यं तथापि अप्रियं न वक्तव्यम् इति कश्चित् श्लोकः अपि वर्तते खलु। अप्रिय अनृतवर्जितम् इति शङ्कराचार्याः लिखन्ति। अप्रियं, यः कश्चित् अन्धः भवति, रे अन्ध इति न वक्तव्यम्, रे अन्ध रे पङ्गु इति न वक्तव्यम्, अप्रियं न वक्तव्यम्। परन्तु अप्रियं यत् तस्य लाभाय भवति, अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः इति रामायणे वयं पश्यामः। अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः इति। अप्रियं भवति परन्तु पथ्यं भवति। पथ्यम् इत्युक्ते अनुसरणीयं भवति। मारीचः रावणं प्रति वदति, रावणः यदा सीताम् अपहर्तुं तत्र मारीचस्य साहाय्यम् अपेक्षते, तदानीं मारीचः वदति एवं न करणीयं, रामः सामान्यः मनुष्यः नास्ति, तथा सः भवन्तं अवश्यं वदिष्यति इति वदति। तस्मिन्नेव समये वदति, अप्रियस्य यद्यपि तव अप्रियं भवति, यदहं वदामि तत् तव मनसि अप्रियं, तव कृते अप्रियं भवति, परन्तु पथ्यम् इत्युक्ते अनुसरणीयम्। अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः इति। केषुचित् सन्दर्भेषु अप्रियमपि वक्तव्यं भवति, केषुचित् सन्दर्भेषु। परन्तु सर्वदा सामान्यतया नियमः कः इत्युक्ते अप्रियमपि न वक्तव्यम्, अप्रियं न वक्तव्यम्, अप्रियम् अनृतमपि न वक्तव्यम्। अप्रियं न वक्तव्यम् इति कृत्वा अनृतमपि न वक्तव्यं, भवान् अत्यन्तं सुन्दरः इति न वक्तव्यम्। एवम् अप्रिय अनृत वर्जनम्, अप्रियवचनं न वक्तव्यं, सत्यं ब्रूयात् प्रियं ब्रूयात् इति अन्यः श्लोकः सामान्यधर्मः वर्तते। सत्यं ब्रूयात् प्रियं ब्रूयात्, न ब्रूयात् सत्यम् अप्रियम्, प्रियञ्च न अनृतं ब्रूयात्, प्रियञ्च न अनृतं ब्रूयात्। प्रियं वदामि इति कृत्वा अनृतं मा वदतु इति न ब्रूयात्, एष धर्मः सनातनः इति कश्चित् श्लोकः वर्तते। एवं सत्यं, सत्यं सत्यवचनम्, अत एव सत्यम् अत्यन्तं प्राधान्यं वहति। अत एव सत्यनारायणः इत्यपि वदामः। सत्यनारायणव्रतम् इत्यत्र व्रतकथायां किमस्ति, सत्यमेव नारायणः, नारायणः एव सत्यमिति अत्र विषयः। सत्यधर्मयोर्मध्ये रामायणे किं तत्र सत्यधर्मयोः विषये चर्चा वर्तते। सत्यं प्रधानं वा धर्मः प्रधानः वा इति। सत्ये धर्मः प्रतिष्ठितः इति अत्र, अथवा धर्मे सत्यः प्रतिष्ठितः इति। अर्थात् यत्र धर्मः नास्ति, यत्र सत्यं नास्ति तत्र धर्मः अपि नास्ति इति। यत्र सत्यं नास्ति तत्र धर्मः अपि नास्ति इति। अत एव रामः स्वपितुः वचनं सत्यं कर्तुं, स्वपितुः वचनम् इत्युक्ते कैकेय्यै वचनं दत्तवान् खलु दशरथः। तद् वचनं सत्यं कर्तुं रामः स्वयमेव
अरण्यं प्रति गच्छति इति वयं रामायणे पश्यामः। सत्यं सत्यवाक् पालनम् इति, सत्यवाक् परिपालनम् इति रामस्य गुणः खलु। एवं सत्यम्, अक्रोधः, अक्रोधः पुनः रामस्य विषये जितक्रोधः इति वदन्ति। जितक्रोधः, क्रोधस्य विषय अर्थः कः? शङ्कराचार्याः एवं वदन्ति, परैः आकृष्टस्य, आक्रोशः, आकृष्टः इत्युक्ते आक्रोशशब्दस्य अर्थः कः? शौटिङ्ग् अट्, शौटिङ्ग्, आक्रोशः, आक्रोशः इति वदामः खलु। आकृष्टः केनचित् निन्दितः इति, अथवा ताडितः, पीडितः, आकृष्टस्य वा अभिहतस्य वा प्राप्तस्य क्रोधस्य उपशमनं, तस्य मनसि क्रोधः न उत्पद्यते। यः कश्चित् निन्दति, यः कश्चित् किञ्चिदिव शारीरकं शारीरकपीडाम् अपि कार्यं करोति, तथापि क्रोधः न भवति इति। क्रोधः यदि मनसि वर्तते चेत् क्रोधः किं करोति? क्रोधः अस्माकं मनसि ज्वलन एव। किं तत्र अन्यः व्याख्याकारः लिखति, अन्तःकरणे ज्वलनात्मकवृत्तिविशेषः इति वदन्ति। ज्वलनात्मकं यदि मम मनसि कस्य कं प्रति कस्य कमपि मनुष्यं प्रति क्रोधः वर्तते, क्रोधः वर्तते चेत् सः सुखी एव भवति, परन्तु मम मनसि एव तं प्रति क्रोधः वर्तते इति कारणात् मम मनसि एव ज्वलनं ज्वलनं भवति। ज्वलनम् इत्युक्ते बर्निङ्ग् वित् रेज् इति वदामः, बर्निङ्ग् वित् रेज् इति। एवं मम मनसि एव बर्निङ्ग् वर्तते, परन्तु सः न जानाति अपि। एवं मयि क्रुध्यते अयं मनुष्यः इति सः न जानाति एव, परन्तु मम मनसि क्रोधः वर्तते इति कारणात् मम मनसि एव ज्वलनं वर्तते इत्यत्र विषयः। सत्यम्, अक्रोधः। त्यागः, त्यागः इत्युक्ते अत्र पुनः पूर्वश्लोके दानमुक्तं। दानं दमश्च यज्ञश्च इति प्रथमश्लोके उक्तं खलु। अभयं सत्त्वसंशुद्धिः इत्यस्य श्लोके, इत्यस्मिन् श्लोके दानं दमश्च यज्ञश्च इति दानमिति उक्तम्। अतः अत्र त्यागः इति शब्दस्य दानमिति न वक्तव्यं। त्यागः इत्युक्ते दानमिति न वक्तव्यं। किं वक्तव्यं तर्हि? कर्मफलत्यागः इति वक्तव्यः। कर्मसन्न्यासमिति वा कर्मफलत्यागः इति वा? कर्मसन्न्यासम् इत्युक्ते यः सन्न्यासी भवति, विविधेषा सन्न्यासी वा विद्वत्सन्न्यासी वा, कर्मसन्न्यासं करोति खलु। परन्तु कर्मफलत्यागं कः करोति इत्युक्ते कर्मयोगी करोति, कर्माणि करोति, परन्तु कर्मफलत्यागं करोति। सोऽपि त्यागः एव, कर्मफलत्यागः अपि त्यागः एव। अत्र सन्दर्भानुसारेण यः सन्न्यासी भवति तस्य कर्मसन्न्यासः भवति, यः गृहस्थः भवति तस्य विषये कर्मफलत्यागः भवति इति अत्र पूर्वश्लोके दानं इतः प्राक् उक्तमिति कारणात् अत्र कर्मफलत्यागः वक्तव्यः। अथवा कामनानां त्यागः। अस्माकं मनसि अनेकाः कामनाः उत्पद्यन्ते खलु। प्रतिनिमेषं कामनाः उत्पद्यन्ते एव। कामनानां त्यागः, कामनानां किञ्चिदिव उपशमः, स एव त्यागः इति। त्यागः। शान्तिः, शान्तिः इति शब्दस्य अर्थः कः? शम इति धातोः उत्पन्नः शब्दः खलु शमः। शमः इत्युक्ते वयं किं पश्यामः तत्र? शमः दमः इत्यत्र। दमः इत्युक्ते बाह्येन्द्रियनिग्रहः, शमः इत्युक्ते अन्तरिन्द्रियनिग्रहः इति वदामः खलु। यदा अस्माकम् अन्तरिन्द्रियनिग्रहः भवति, अर्थात् अन्तःकरणस्य निग्रहः भवति, तर्हि तदानीम् अस्माकं शान्तिः अपि भवति। या चित्तस्य किं प्रसन्नता वर्तते, सा प्रसन्नता एव शान्तिः। अस्माकं मनसि अन्तःकरणनिग्रहवशात् या प्रसन्नता मनसि भवति, सा प्रसन्नता एव शान्तिः इति। एवम् अन्तरिन्द्रियनिग्रहः। साधक आचार्याः किं किम् अन्यदपि कथयन्ति, वदन्ति, यदा अस्माकं कश्चित् क्लेशः भवति, अस्माकं पापस्य क्षयः अभवत् इति चिन्तनीयम् इति। किमपि कश्चित् क्लेशः आगच्छति, चेत् किं पूर्वमपि भगवद्गीतायां वयं दृष्टवन्तः, किं यदा सुखम् आगच्छति तदा किं किं दुःखेषु अनुद्विग्नमनः सुखेषु विगतस्पृहः इति वयं दृष्टवन्तः खलु। यदा दुःखानि भवन्ति तदानीं किं चिन्तनीयम्? ओ मम पापस्य क्षयः जातः इति। यदा सुखं भवति तदानीं किं चिन्तनीयम्?
अरे रे मम पुण्यस्य क्षयः जायमानः वर्तते इति चिन्तनीयमिति साधकानां विषये एवम् उक्तं। सामान्यमनुष्याणां विषये अन्यः विषयः, परन्तु साधकानां विषये तत्र परिवर्तनं भवति, वाल्यू परिवर्तनं भवति इति। एवम् अत्र शान्तिः इत्युक्ते अन्तःकरणस्य उपशमनम्। अनन्तरं च अन्ये अथवा अन्यथा अपि वक्तुं शक्नुमः, शास्त्राणाम् अध्ययनेन, एवमेव आत्मनः परिशीलनेन, आत्मन अन्तःकरणे मालिन्यं यदा निर्मूलितं भवति, मालिन्यं यदा अपगतं भवति, तदानीं चित्तस्य शान्तिः भवति इति, चित्तस्य किं प्रसन्नता भवति खलु, सा प्रसन्नता एव शान्तिः इति। अनन्तरं च अपैशूनां, पिशुनः इति शब्दस्य अर्थः कः? पिशुनः इत्युक्ते अन्येषां पुरुषः अन्य अन्य अन्यजनानां रन्ध्राणां प्रकटीकरणं, दोषाणां प्रकटीकरणम्। अत्र एवं तस्य डेफिनेशन् एवं वर्तते, निर्वचनम् एवं वर्तते, परस्मै पररन्ध्रप्रकटीकरणम् इति। परस्मै पररन्ध्रप्रकटीकरणं पैशुनं, पैशुनं, पिशुनस्य भावः अथवा पिशुनत्वमिति वा। किं परस्मै पररन्ध्रप्रकटीकरणं, तत्र मम मित्रं कश्चित् वर्तते, तस्य पुरतः अन्यस्य जनस्य दोषान् अहं प्रकटयामि, अर्थात् कैरिङ्ग् टेल्स् इति आङ्ग्लभाषायां वक्तुं शक्नुमः, अथवा क्यारेक्टर् असासिनेशन् इति वक्तुं शक्यते, क्यारेक्टर् असासिनेशन् इति। एवं क्यारेक्टर् असासिनेशन् सर्वदा वयं बहवः जनाः कुर्वन्ति एव, बहवः जनाः पास् टैम् रूपेण कुर्वन्ति, आनन्दमपि अनुभवन्ति, परन्तु साधकैः एवं न करणीयम् इति। अपैशुनं, पैशुनस्य अभावः एव अपैशुनम् इति। एवं पररन्ध्रप्रकटीकरणं कदापि न करोति इति। एवञ्च अनन्तरं किं, दया, दया, दया इत्युक्ते, दया अपि वयं जानीमः एव, दया अपि दैवी गुणः एव, दया इति। या देवी सर्वभूतेषु दयारूपेण संस्थिता इति वयं तत्र पठामः खलु। एवं दया, दया किं, न केवलं भूतदया, भूतजन्तूनां विषये दया इति कश्चित् एकः अर्थः, अर्थात् भूतयज्ञः इत्यपि वयं वदामः खलु। भूतयज्ञे वयं किं कुर्मः, भूतेभ्यः किञ्चिदिव अन्नम् इत्यादिकं दद्मः वयं, सा भूतदया भवति। परन्तु अत्र दया इत्युक्ते सर्वेषां प्रति, मनुष्याणां प्रति, मुख्यतः मनुष्याणां प्रति एव दया तत्र अपेक्षिता खलु। मनुष्याणां विषये यः कश्चित् दुःखे वर्तते चेत्, ये जनाः दुःखिताः भवन्ति तेषां विषये दया अपेक्षिता इति। तत्र पतञ्जलेः सूत्रमपि एकं वर्तते, मैत्री करुणा मुदितोपेक्षाणां सुख दुःख पुण्यापुण्यविषयाणां भावनातः चित्तप्रसादनम् इति एकं सूत्रं वर्तते, पतञ्जलेः सूत्रमेकं वर्तते। मैत्री करुणा, करुणा कुत्र इत्युक्ते, मैत्री करुणा मुदित उपेक्षाणां सुख दुःख, दुःखिताः ये जनाः भवन्ति तेषां विषये करुणा अपेक्षिता इति। यदि शक्यते चेत् तेषां साहाय्यं करणीयमिति तत्र तत्र वक्तव्यमेव न भवति, साहाय्यं कर्तव्यम् इत्येव तत्र अर्थः। तूष्णीं दया लिप्सिम्पति इति न, लिप्सिम्पति इति न, किञ्चिदिव यथाशक्ति साहाय्यं करणीयम् इत्यपि। दया, दया भूतेषु सर्वेषु भूतेषु। अलोलुप्त्वं, लोलुप, लोलुपः, लोलुपः इत्युक्ते किं, यदा मम इन्द्रियाणां पुरतः सुन्दराणि वस्तूनि दृश्यन्ते चेत्, ओ इदं प्राप्तव्यम्, इदं प्राप्तव्यम् इति मम मनसि लोलुपत्वं तत्र उत्पद्यते। यदा अहं लोलुपः भवामि, तान् दृष्ट्वा ओ एतत् प्राप्तव्यम् इति मम मनसि लौल्यं, चित्तस्य लौल्यम् इत्यपि कथयन्ति। लोलुपत्वं, लोलुपत्वस्य अभावः अलोलुपत्वं। यद्यपि अलोलुपत्वम् इति वक्तव्यं, तत्र अलोलुप्त्वम् इति आर्षप्रयोगः इति व्याख्याकारः लिखितवन्तः श्रीधरीयव्याख्यायां। ते लिखन्ति, अलोलुपत्वम् इति शब्दः, लोलुपस्य भावः लोलुपत्वं। कश्चित् मनुष्यः लोलुपः, इन्द्रियाणां पुरतः वस्तूनि वर्तन्ते, तान् दृष्ट्वा सः लोलुपः भवति, एतत् प्राप्तव्यम् इति टेम्प्टेशन्, अथवा गेट्स् इमिडियेट्लि टेम्प्टेड्, एवं भवति, सः लोलुपः इति।
विषयलोलता इति वदामः, विषयलोलुपः इति वदामः। यः कश्चित् सर्वदा इन्द्रियसुखेषु एव वर्तते, सः लोलुपः, तं लोलुपम् इति वदामः। एवं लोलुपत्वस्य अभावः अलोलुपत्वम्। अलोलुप्त्वम् इति आर्षप्रयोगः। यद्यपि इन्द्रियाणां पुरतः विषयाः वर्तन्ते, तदापि मनः विक्रियं न प्राप्नोति इति। किं तत्र किमपि वाक्यं, कालिदासस्य वाक्यमपि वर्तते खलु, किं तत् वाक्यं, वाक्यं किं तत् वाक्यं, त एव धीराः इति एकं वाक्यं वर्तते। यद्यपि विषयाः यद्यपि पुरतः वर्तन्ते, तथापि मनः विक्रियत्वं न जायते इति किमपि वाक्यं वर्तते। एवं दया भूतेषु अलोलुपत्वम्। अनन्तरं च मार्दवम्। मार्दवम् इति शब्देन किं, मृदुता, मृदुत्वमेव मार्दवम्। मृदु इति शब्दं वयं जानीमः। अथवा मनसः कोमलत्वं। यः कश्चित् किमपि करोति, तदानीं तं प्रति रोषः वा क्रोधः वा न उत्पद्यते। मृदुस्वभावेन एव तेन सह वयं व्यवहरामः। मनसि काठिन्यं न वर्तते, मनसि काठिन्यं न वर्तते। राजानः भवन्ति, तेषां मनसि काठिन्यं तत्र अपेक्षितं वर्तते, परन्तु साधकानां मनसि काठिन्यस्य का आवश्यकता नास्ति। यः कश्चित् अपकरोति चेदपि तं प्रति तं प्रति मृदुस्वभावः, तं प्रति मृदुस्वभावेन वयं व्यवहरामः चेत् अस्माकं मनसि अपि शान्तिः भवति, सर्वेषां शान्तिः एव भवति इति। मार्दवं। ह्री। ह्री इत्युक्ते लज्जा इति शब्दः। लज्जा इति अर्थः, लज्जा अपेक्षिता, लज्जा, ह्रीः। लज्जा कस्मात् कारणात् इत्युक्ते तत्र अशास्त्रीयकर्मसु यदि अशास्त्रीयकर्मसु प्रवर्तने लज्जा इति। साधकः, न केवलं साधकस्य विषये, परन्तु सर्वेषां विषये अपि एते गुणाः अपेक्षिताः। साधकानां विषये विशेषतः अपेक्षिताः, परन्तु अन्येषां विषये अपि अपेक्षिताः। ह्रीः इत्युक्ते ह्रीः इत्यपि दैवीगुणः। वयं पूजासन्दर्भे अपि एकं मन्त्रं वर्तते, ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे इति एकं मन्त्रं वर्तते खलु। तत्र किं, ह्रीश्च ते लक्ष्मीश्च पत्न्यौ। यदा ह्री भवति तदा श्रीः अपि आगच्छति इति। ह्रीश्च ते लक्ष्मीश्च, ह्रीः श्रीः इति। यत्र ह्रीः भवति तत्र श्रीः अपि भवति इति। यत्र लज्जा भवति, लज्जा लज्जायाः कारणात् किं भवति, लज्जायाः कारणात् श्रद्धा भवति, श्रद्धायाः कारणात् कान्तिः भवति, कान्तेः कारणात् लक्ष्मीः अपि आगच्छति इति तत्र अपराजितास्तोत्रे वयं पश्यामः। एवं ह्रीः ओके, यत्र ह्रीः वर्तते तत्र श्रीः अपि आगमिष्यति इति। ह्रीः अर्थात् अत्र अन्यः व्याख्याकारः लिखति, अकार्यकरणे मनसः संक्षोभः इति। किमपि अकार्यं करणीयम्, अकार्यम् इत्युक्ते दुष्कार्यम्, अधार्मिकं कर्म करणीयं चेत् तत्र मनसि क्षोभः जायते। सः क्षोभः एव किं तत्र ह्रीः इत्युक्तम्। अचापलं। चापलम् इत्युक्ते कारणं विना पाणिपादानां चालनमिति। कारणं विना केचन जनाः पादौ चालयन्ति, केचन जनाः हस्तौ चालयन्ति, हस्तपादादीनां तूष्णीं कारणं विना चालयन्ति। एतत् सर्वमपि अस्माकं बाडी लैंग्वेज इति वदन्ति खलु। तत्र किं, तत्र मनसः अस्थैर्यं प्रकटयति। यः कश्चित् तूष्णीं पाणिपादानां चालनं करोति, तत्र मनसि स्थैर्यं नास्ति इत्येव तत्र ज्ञातव्यं भवति। बाडी लैंग्वेज इति वदामः खलु। एवं मार्दवं ह्रीरचापलम्। एतानि सर्वाण्यपि तत्र दैवी गुणाः एव इति। अनन्तरश्लोकं पश्यामः। अनन्तरश्लोकं पठतु श्रीनिवास। तेजः क्षमा। एवाचार्य। तेजः क्षमा धृतिः शौचमद्रोहो नातिमानिता भवन्ति सम्पदं दैवीमभिजातस्य भारत। पूर्वश्लोके अलोलुप्त्वम् इत्यत्र कालिदासस्य वचनम् एवं मम स्मरणं नागतं। विकारहेतौ सति न विक्रियन्ते
येषां न चेतांसि त एव धीराः इति। विकारहेतौ सति यद्यपि विकारहेतु अस्माकं परतः वर्तते तथापि अस्माकं मनः विकारं न प्राप्नोति। न विक्रियन्ते येषां चेतांसि त एव इत्युक्ते ते एव धीराः इति तत्र कालिदासेन उक्तम्। अत्र अस्मिन् तृतीयश्लोके किम् अन्ये केचन गुणाः उक्ताः। तेजः, क्षमा, धृतिः, शौचम्, अद्रोहः, नातिमानिता इति एक एव शब्दः। नातिमानिता, न प्लस् अतिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य। हे भारत, हे भारत, दैवीं सम्पदम् अभिजातस्य पुरुषस्य एते गुणाः भवन्ति इति। दैवीं सम्पदम् अभिजातस्य इत्युक्ते दैवीं सम्पदं प्राप्य जन्म प्राप्तस्य। अभिजातः इत्युक्ते किं? दैवीं सम्पदमनुसृत्य जातस्य। अभिजातस्य इत्युक्ते दैवीं सम्पदमनुसृत्य दैवीं सम्पदं प्राप्य जन्म प्राप्तस्य इति। जातस्य एवं भवति इति। किं? या एते गुणाः भवन्ति इति। के गुणाः? तेजः। तेजः इति शब्देन आचार्याणां भाष्यं वयं पश्यामः चेत् तेजः प्रागल्भ्यम् इति ते लिखन्ति। तेजः इत्युक्ते प्रागल्भ्यं, प्रागल्भ्यं प्रगल्भता इति वयं वदामः। प्रगल्भः इत्युक्ते वेरि असर्टिव् इति आङ्ग्लभाषायां वक्तुं शक्नुमः। प्रगल्भ, मनुष्याः प्रगल्भाः भवन्ति। राजानः अथवा उत्तमपदव्यां ये जनाः भवन्ति ते जनाः प्रायेण प्रगल्भाः भवन्ति। किं तत् इत्युक्ते असर्टिव्नेस्। यत्र आत्मविश्वासवशात् अहम् एतावान् अस्मि, अहम् एतावान् अस्मि इति किञ्चिदिव उच्चैः सः भाषणं करोति, उच्चैः वदति, सर्वत्र हेवी वेट् रूपेण वर्तते। तदेव तत्र तेजः इति कथ्यते। परन्तु साधकानां विषये कीदृशः तेजः? अत्र काचित् हिन्दी व्याख्या वर्तते। रामसुखदास महाशयः इति न, रामदास स्वामिनः स्वामिनां व्याख्या। एवं ते लिखन्ति। तत्र तेजः इत्युक्ते द्विविधं तेजः वर्तते। लौकिकानां तेजः अन्यत्, साधकानां तेजः अन्यत्। लौकिकानां तेजः कथं भवति इत्युक्ते तेषां सामर्थ्यकारणात् अहम् एवं समर्थः इति सर्वदा अहम् आत्मविश्वासेन सह अग्रे गच्छामि। तत्र अन्ये जनाः अपि मां दृष्ट्वा किञ्चिदिव सङ्कोचं प्राप्नुवन्ति, मां दृष्ट्वा किञ्चिदिव बिभ्यति अन्ये जनाः अपि। सः अपि तेजः। परन्तु साधकानां विषये कीदृशः तेजः इत्युक्ते सत्त्वगुण वर्धनेन, सत्त्वगुणानाम् अभ्यासवशात्, सात्विकगुणानाम् अभ्यासवशात् किं भवति? तस्य स्वभावे सौम्यत्वम् आगच्छति। सौम्यत्वं, गम्भीरत्वम् इत्यादि। गाम्भीर्यं समुद्रैव गाम्भीर्ये इति रामम् अधिकृत्य वाल्मीकिः वदति। एवं गाम्भीर्यं, सौम्यत्वम् इत्यादि गुणाः इत्यादि तत्र स्फुटतया दृश्यन्ते। तदानीम् अन्ये जनाः तं दृष्ट्वा किञ्चित् आदरेण पश्यन्ति, भक्त्या पश्यन्ति। अथवा किं तत्र यथा ऋषीणां विषये, ऋषीणां दर्शनेन तेषां तेजः दृष्ट्वा वयमपि ते नम्रीभावं वयमपि नम्रीभावं प्राप्नुमः। एवमेव अन्ये जनाः नम्रीभावं प्राप्नुवन्ति इति कारणात् साधकानां विषये अन्यत् तेजः, सामान्यजनानां विषये अन्यत् तेजः इति। तेजः एवमेव क्षमा। क्षमा इत्यपि वयं जानीमः। क्षमा इत्युक्ते फर्गिव्नेस् इति आङ्ग्लभाषायां। तेजः इत्युक्ते असर्टिव्नेस् आर् बोल्ड्नेस् इति। क्षमा इत्युक्ते फर्गिव्नेस् इति। कदा फर्गिव्नेस्? यदा अहं बलहीनः भूत्वा ओके अहं तूष्णीं सहामि, कष्टान् सर्वान् अपि सहामि इति वदामि चेत् सा क्षमा न भवति। यद्यपि कश्चित् मां प्रति मम अपकारं करोति, तं पुनः प्रत्यपकारं कर्तुं शक्तिः वर्तते। प्रत्यपकारं कर्तुं शक्तिः वर्तते चेदपि अहं प्रत्यपकारं न करोमि। तम् अहं किं क्षमां करोमि। सा क्षमा भवति इति।
आचार्याः लिखन्ति कश्चित् आक्रोशति अथवा अपकरोति तथापि मनसि अविकारः यदा वर्तते सा क्षमा इति। सामर्थ्यं वर्तते चेदपि अहं क्षमां करोमि इति। तेजः क्षमा। एवमेव धृतिः। धृतिः किम्? धृतिः इत्युक्ते यद्यपि कश्चित् क्लेशः भवति, शरीरस्य वा मनसः वा क्लेशः भवति, यद्यपि क्लेशः भवति तदानीमपि धैर्यं न जहाति। धैर्यं न जहाति। धृतिः इति फार्टिट्यूड् इति वदामः खलु आङ्ग्लभाषायां। नायकाः नायकानां नायकाणां विषये अयं गुणः अत्यन्तम् अपेक्षितः। अनुदिनं क्लेशान् सम्मुखीकुर्वन्ति ते। अनुदिनं कश्चित् नूतनः क्लेशः आगच्छति, तान् सर्वानपि सम्मुखीकृत्य धैर्येण यदि भवति चेत् स एव नायकः, स एव धीरः भवति खलु। एवं धृतिः इत्युक्ते यद्यपि शरीरस्य वा मनसः वा क्षोभः अथवा ग्लानिः भवति तथापि धैर्यं न जहाति, धैर्येण एव अग्रे गच्छति। सा शक्तिरेव धृतिः इति। साधकानां विषये अपि धृतिः अपेक्षिता। कीदृशी धृतिः इत्युक्ते यद्यपि विघ्नानि भवन्ति, विघ्नानि सर्वाण्यपि अतिक्रम्य अतीत्य अग्रे गन्तव्यमिति। यद्यपि विघ्नानि भवन्ति तथापि मनसः स्थैर्यं न हातव्यं, न त्यक्तव्यम्। ओ साधना मया न कर्तुं शक्यते, अहं त्यजामि, भगवद्गीता पठितुं न शक्यते इति अधैर्यं न प्राप्तव्यम् इति अत्र विषयः। धृतिः। शौचं लौकिकानां विषये अपि धृतिः अपेक्षिता। साधकानां विषये अन्या प्रकारा धृतिः अत्र अपेक्षिता इति। शौचं। शौचमपि कीदृशं शौचं? सबाह्याभ्यन्तरशुचिः इति वयं सन्ध्यावन्दनसमये वदामः। अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरशुचिः इति वदामः। बाह्यशुचिः अभ्यन्तरशुचिः इति। बाह्यशुचि शौचं किम्? किं सम्यक् स्नानं करोमि। केचन जनाः किं किं सेण्ट् इत्यादिकमपि तत्र कुर्वन्ति। तत् शौचं न भवति, अशौचमेव भवति। यदा स्नानं कृत्वा सर्वाणि अपगच्छन्ति, सर्वं मलम् अपगच्छति तदानीमेव शौचं भवति। यदि सेण्ट् इत्यादिकं भवति तदपि बाह्यं मलमेव भवतु। परन्तु शौचम् आभ्यन्तरशौचम् इत्युक्ते मनसि, अस्माकं मनसि अन्येषां प्रति द्रोहबुद्धिः वा किमपि किं तेषां विषये किं किमपि क्लेशः भवतु इति चिन्तनं वा इत्यादि द्वेषः न भवति। एवं भवति चेत् तत् शौचमेव। एवमेव अर्थशौचमपि वर्तते। अर्थशौचः इति अर्थशौचम् इत्युक्ते अर्थमित्युक्ते मनी विषये अन्ये बहवः जनाः तेषां शुचित्वं न भवति। अतः एव अन्ये जनाः बिजनेस् जनाः एवं वदन्ति, ओहो अयं 1,00,000 रूप्यकाणि दद्मः चेत् अयं न नमते, यदि 10,00,000 रूप्यकाणि दद्मः चेत् अवश्यं न नमते। यदि 10,00,000 रूप्यकाणि दद्मः चेत् न लभते, न नमते, पुनः ततोपि अन्यत् किञ्चित् अधिकं दद्मः, तदानीं मनुष्यः कैन् ऑलवेज बी बॉट by some money in every man has his price इति ते वदन्ति। सर्वेषां विषये तेषां तेषां मूल्यं वर्तते इति बिजनेस् जनानां एकः नियमः वर्तते। एवम् अत्र अर्थशौचम् अपि अपेक्षितं। परन्तु साधकानां विषये अर्थशौचस्य प्रसक्तिः न भवति। साधकानां विषये धनस्य अपेक्षा अपि न भवति खलु। साधकानां विषये मनसः शौचम् अन्या भवति। अर्थात् परेषां विषये द्रोहचिन्तनं किमपि न भवति इति अत्र विषयः। मनसः शुचित्वम्। एवमेव अद्रोहः। द्रोहः इत्युक्ते द्रुह इत्युक्ते परजिघांसा इति शङ्कराचार्याः लिखन्ति तत्र। अद्रोहः इत्यत्र धृतिः देहेन्द्रियेषु अवसादं प्राप्तेषु अपि ओके अंतःकरणवृत्तिविशेषः। शौचं द्विविधं, बाह्यम् आभ्यन्तरं च। मनोबुद्ध्योः नैर्मल्यं, माया रागादि कालुष्याभावः इति ते वदन्ति। मायाव्यवहारः इत्युक्ते बाह्यम् अहम् एकं वदामि,
मनसि अन्यत् चिन्तनं भवति। एवं भवति चेत् सा माया भवति। माया रागादि कालुष्याभावः। एवमेव अद्रोहः इत्युक्ते परजिघांसाभावः। जिघांसा इत्युक्ते हन्तुमिच्छा, हन्तुमिच्छति जिघांसा इति। जिघांसा अभावः इत्युक्ते अहिंसनम् इत्येव। पर अद्रोहः, तूष्णीमद्रोहः, अयं हन्तव्यः इत्येवं मम अयं हतः चेत्, अयं मनुष्यः हतः चेत् अहम् उत्कृष्टो भविष्यामि, अतः तस्य अपेक्षया अहम् उत्कृष्टो भविष्यामि। यदि सः हतो भवति चेत् अहमेव उत्कृष्टो भविष्यामि इति द्रोहबुद्धिः इति वदामः। अद्रोहः। एवं न अतिमानिता। मानित, मानः शब्दस्य अर्थं वयं पूर्वमपि ज्ञातवन्तः। मा इत्युक्ते मा, माने, मा इति धातुः वर्तते। मा इति धातोः अर्थः कः? मेजरिङ्ग् इति। अन्येषाम् अपेक्षया, अन्यस्य अपेक्षया अहम् उत्तमः वा, उत्कृष्टः वा, निकृष्टः वा इति सर्वदा अपेक्षा भवति। किमपि कश्चित् मित्रम् आगच्छति अथवा कश्चित् मनुष्यः आगच्छति, तेन सह वर्तनेन अयं मत्तः उत्कृष्टो वा निकृष्टो वा इति मनसि चिन्तनं भवति एव। तदनुसृत्य एव अस्माकं व्यवहारः भवति। अयं निकृष्टः जनः चेत् तं प्रति व्यवहारः अन्यरूपेण भवति। यदि उत्कृष्टः भवति चेत् अस्माकं व्यवहारः अन्यरूपेण भवति। परन्तु तत्र एवं मानिता इति भवति, मानित्वं भवति। ओ अहम् एवम् अस्मि इति। अतिमानिता इत्युक्ते ओ सर्वे जनाः मां प्रशंसेयुः। यत्र यत्र अहं सभायां गच्छामि तत्र तत्र सर्वे जनाः तत्र उत्थाय मम आह्वानं प्रकटयन्तु, अथवा गजमालां तत्र यदि मम गले स्थापयन्ति चेत् तत् उत्तमं भवति। सर्वे जनाः मां जय जय ध्वानान् कुर्युः इत्यादि चिन्तनं भवति। राजकीयक्षेत्रे ये जनाः भवन्ति तेषां मनसि एवं भवति। यदि केचन जनाः चीर् लीडर्स् न वर्तन्ते चेत् तेषां सभायां तेषां तुष्टिः वा न भवति। एवम् अतिमानित, अहमेव उत्कृष्टः, सर्वे मम आदरं कुर्युः इति भावना। आत्मनि पूज्यत्वभावः अतिमानिता भवति। न अतिमानिता, अतिमानितायाः अभावः नातिमानिता इति। अतिमानितायाः अभावः एव नातिमानिता इति। शङ्कराचार्याः किं लिखन्ति? अत्यर्थं मानः अतिमानः। मानः, अहं तु उत्कृष्टः इति अतिमानः। सः यस्य विद्यते सः अतिमानी। यस्य अतिमानः विद्यते सः अतिमानी। तद्भावः अतिमानिता। एवम् अतिमानिता इति नौन् भवति भावार्थे। तदभावः नातिमानिता। आत्मनः पूज्यता अतिशयभावना अभावः। सर्वे जनाः मां पूजयेयुः इति भावना तस्य मनसि न भवति इति। यत्र यत्र अहं गच्छामि सर्वे जनाः मां पूजयेयुः इति भावना न भवति इति नातिमानिता। एते सर्वे गुणाः अत्र षड्विंशतिगुणाः अत्र समाप्ताः। किं प्रथमश्लोकादारभ्य अभयं सत्त्वं शुद्धिः इति अभयम् इति शब्दात् आरभ्य अत्र नातिमानिता इति शब्दपर्यन्तं कति गुणाः त्रिषु श्लोकेषु अपि 36 गुणाः तत्र वर्णिताः सन्ति। न अतिमानिता भवन्ति सम्पदं दैवीमभिजातस्य हे भारत इति। हे भारत, दैवीं सम्पदमनुसृत्य उत्पन्नस्य अग्रिमश्लोके वदति। अग्रिमश्लोके अर्जुनस्य शङ्कां परिहरन् श्रीकृष्णः वदति। अर्जुनस्य मनसि शङ्का उत्पद्यते खलु, एते सर्वे गुणाः दैवी गुणाः इति यदा वदति। दैवी सम्पत्तिः तत्सर्वमपि इदं सर्वमपि यदा श्रीकृष्णः वदति अर्जुनस्य मनसि अहं मयि दैवी सम्पद् वर्तते वा आसुरी सम्पद् वर्तते वा इति अर्जुनस्य मनसि शङ्का प्रायः उत्पद्यते। अत एव तां शङ्कां परिहरन् श्रीकृष्णः वदति न त्वं शङ्कां मा कुरु, अथवा मा शुचः, शोकं मा कुरु, सम्पदं दैवीमभिजातोऽसि इति अग्रे श्रीकृष्णः वक्ष्यति। तदपि वयं पश्यामः। तत्र त्वं दैवीं सम्पदम् अभिजातस्य, अर्थात् दैव्या सम्पत्त्या सह जातस्य इति। दैव्या सम्पत्त्या सह उत्पन्नस्य अथवा जन्म प्राप्तस्य। एते गुणाः सर्वे गुणाः तस्य भवन्ति। न भवन्ति चेत् अभ्यस्तव्या एव।
दैवीगुणाः सर्वदा सर्वैरपि अभ्यस्तव्याः, लौकिकैः वा साधकैः वा सर्वैरपि एते गुणाः सर्वैरपि अभ्यस्तव्याः इति अत्र विषयः। अत्र इदानीं विरमामः। कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नाः न सन्ति आचार्य। विरमामः। हरिः ओम् तत्सत्।